आदिभ्यो ब्रह्मविद्यासम्प्रदायकर्तृभ्यो वंशर्षिभ्यो महद्भ्यो नमो गुरुभ्यः। सर्वोपप्लवरहितः प्रज्ञानघनः प्रत्यगर्थो ब्रह्मैवाहमस्मि ब्रह्मैवाहमस्मि। शंकरं शंकराचार्यं केशवं बादरायणं सूत्रभाष्यकृतौ वन्दे भगवन्तौ पुनः पुनः। ईश्वरो गुरुरात्मेति मूर्तिभेदविभागिने व्योमवद्व्याप्तदेहाय दक्षिणामूर्तये नमः। ॐ सहनाववतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। वेदो नित्यमधीयतां तदुदितं कर्मस्वनुष्ठीयतां तेनेशस्य विधीयतामपचितिः काम्ये मतिस्त्यज्यतां पापौघः परिधूयतां भवसुखे दोषोऽनुसन्धीयताम् आत्मेच्छाव्यवसीयतां निजगृहात् तूर्णं विनिर्गम्यताम्। अत्र एतस्मिन् प्रथमे श्लोके अस्माकं ऋषीणाम् एषा या परंपरा अस्ति सा परंपरा एव अस्माकं शैली अस्ति। अस्माकं जीवनशैली इति वदामः, अस्माकं पद्धतिः जीवनस्य इति वा वदामः। अतः एतस्मिन् सम्पूर्णे प्रथमे श्लोके कथं सा शैली इति एकवारं सामान्यतः अवलोक्य अनन्तरम् अग्रे गच्छामः। वयं एतत् जानीमः, अस्माकं परंपरा आर्ष परंपरा अस्ति। संस्कृतिः सनातना संस्कृतिः अस्ति, अर्थात् एका एव संस्कृतिः आदिकालतः केवलम् एतस्मिन् क्षेत्रे एव अस्माकं भारतवर्षे एव दृश्यते। यस्याः संस्कृतेः परिवर्तनं नास्ति। कदाचित् किमपि परिवर्तनं भवति चेदपि तत् पुनः स्वस्य स्वरूपं प्राप्नोति। अतः अस्माकम् आर्य परंपरायां बाल्यावस्थायाम् अध्ययन सामर्थ्यं यदा आगच्छति तदा अध्ययनम् इति प्रामुख्यमस्ति। तदर्थं ब्रह्मचर्यावस्था इति उच्यते, अर्थात ब्रह्मचर्याश्रमः इति आश्रमनाम्ना शिक्षणं सर्वं समाप्य विद्याभ्यासं समाप्य अनन्तरं तेन एतस्मिन् जगति व्यवहाराय सर्वाणि कार्याणि करणीयानि भवन्ति। सः व्यवहरति, व्यवहारं करोति। व्यवहारस्य अर्थः अस्ति परस्परं व्यवहारः। कुटुम्बिनः सन्ति, सामाजिकाः सन्ति, तत्र समाजस्य काचित् व्यवस्था अस्ति। पुनः कुटुम्बपोषणं, सुखसुविधानाम् अर्जनं, व्यवसायः, जीवने सर्वेषाम् अंशानां कृते व्यवहारः इति उच्यते। अतः सः व्यवहरति। सः आश्रमः गृहस्थाश्रमः, पश्चात् सः गृहस्थाश्रमस्य सर्वमपि उत्तरदायित्वं
पुत्रेभ्यः दत्वा स्वयं हरिकीर्तनं करोति अथवा स्वस्य सामर्थ्यानुसारं सः समाजसेवां करोति। सः विद्यावान् अस्ति अतः पाठयति, बालान् पाठयति, विना मूल्यं सेवां करोति, यथा वयं संस्कृतं पाठयामः तद्वत्। यदि सः चिकित्सकः अस्ति तर्हि कुत्रचित् ग्रामं गत्वा वने तिष्ठति, एकान्तवासं करोति, अनन्तरं सेवामपि करोति, औषधमपि ददाति। एवं स्वस्य स्वस्य सामर्थ्यानुगुणं सः कार्यप्रवृत्तः भवति। सः एव आश्रमः उच्यते वानप्रस्थाश्रमः। तदनन्तरं वानप्रस्थाश्रममपि त्यक्त्वा अन्ते सः सन्न्यस्ताश्रमं प्रविशति इति अस्माकं जीवनशैली अस्ति। अतः ये कवयः यदा वर्णनं कुर्वन्ति काव्येषु तदा ते तस्य उल्लेखमपि कुर्वन्ति। यदि वयं स्मरामः तर्हि रघुवंशवर्णनसमये कविः कालिदासः अपि रघुवंशः कीदृशः आसीत् इति वर्णनं करोति। शैशवेभ्यश्च विद्यानां वार्धके मुनि यौवने विषयैषिणां वार्धके मुनिवृत्तीनां योगेनान्ते तनुत्यजाम्। जीवन शैली आसीत्। शैशवे शिशु अवस्थायाम् अर्थात ब्रह्मचर्य अवस्थायाम् अभ्यस्त विद्यानां विद्याभ्यासं कुर्वन्ति स्म। यौवने विषयैषिणां विद्याभ्यासस्य अनन्तरं गृहस्थाश्रमं प्रविशन्ति स्म, जगतः सर्वाणि कार्याणि पश्यन्ति स्म। तदनन्तरं वार्धके मुनिवृत्तीनां वृद्धावस्थायाः आरम्भः यदा जायते स्म तदा ते सर्वमपि उत्तरदायित्वं त्यक्त्वा मुनिवृत्ति इत्युक्ते आर्षपरम्परा, आर्षजीवनं, तत्र पुनः केवलम् आवश्यकम् अस्ति तावदेव स्वीकृत्य तिष्ठन्ति स्म, कार्यं कुर्वन्ति स्म, आराधनां कुर्वन्ति स्म, योगाभ्यासं कुर्वन्ति स्म। अन्ते योगेन अन्ते इत्युक्ते सन्न्यस्ताश्रमे तनुत्यजाम, योगेन तनुत्यजाम, योगद्वारा योगबलेन जीवनं जीवित्वा शरीरस्य त्यागं कुर्वन्ति स्म इति अस्माकं परम्परा आसीत्। अतः सा परम्परा अत्र सूचिता भवति। पश्यतु, वेदो नित्यम् अधीयताम्, आरम्भे विद्याभ्यासः, तदुदितं कर्म स्वनुष्ठीयताम्, यत् कर्म उक्तमस्ति तस्य सम्यक् आचरणं करोतु। तेन आचरणेन अर्थात् तत्र तेषु कर्मसु अस्माभिः ईश्वराधना अपि योजनीया, येन कर्माणि शुद्धानि भवन्तु। अतः कर्मयोग भावना आनीता, तेन ईशस्य अपचितिः विधीयतां, सेवां क्रियताम् इति। पुनः सेवा समये अस्माकं सकामकर्माणि सन्ति, इच्छाः सन्ति, शनैः शनैः इच्छाः अपि त्यक्तव्याः, निष्कामकर्माणि करणीयानि। अतः काम्ये मतिस्त्यज्यताम् उक्तं। पुनः एवं रीत्या निष्कामरीत्या योगभावनया यदि कार्यं कुर्मः तर्हि स्वाभाविकतः अस्माकं मनः पवित्रं भवति, हृदयं पवित्रं भवति, अन्तःकरणं शुद्धं भवति। शुद्धान्तःकरणं यदा भवति तदानीमेव उपदेशादीनां ज्ञानं भवति, तेन चिन्तनं भवति, तस्मादेव आत्मसाक्षात्कारः भवति, तस्मादेव ब्रह्मचिन्तनं जायते, ब्रह्मसाक्षात्कारः भवति, अन्यथा ब्रह्मसाक्षात्कारः भवितुं नार्हति। अतः तेन पापौघः परिधूयताम्, पापौघः परिधूयताम् अर्थात् अंतःकरणस्य पवित्रीकरणं। तत्समये अंतःकरणस्य पवित्रीकरणसमये महामहाकार्याणि त्यक्तानि भवन्ति, परन्तु लघु लघु कार्याणि, लघु लघु मानसिकभावनाः न गच्छन्ति। अतः किं करणीयमस्ति? संसारस्य विषयेषु सर्वेषु दोषदर्शनम् अर्थात् तेषाम् अनित्यता, तेषां कारणात् केवलं संसारप्राप्तिः अस्ति इति चिन्तनं कुर्मः चेत् स्वयमेव ते त्यक्ताः भवन्ति विषयाः। एवं यदा ते त्यक्ताः अपि विषयाः भवन्ति, अस्माकम् इदानीं स्थितिः अस्ति, अर्थात् यथा युद्धं कर्तुं कंप्लीट यूनिफॉर्म मध्ये सैनिकः अस्ति, शस्त्रं सर्वं सिद्धमस्ति, सेना सज्जा अस्ति, अनन्तरं फायर, साक्षात् आदेशः। अतः आचार्यः वदति एतावता प्राप्य किं करणीयमस्ति? तेन यदा एषा स्थितिः प्राप्ता तदा आत्मेच्छा व्यवसीयताम्। अत्र स्क्रीन् अपि एकवारं दर्शयामि।
सा एव परंपरा अत्र दीयते। वेदान अधीत्य वेदार्थंच अवगत्य वेदोक्त कर्मसु प्रवृत्त्यर्थम आचार्य जैमिनिः धर्ममीमांसायां वदति। यथा ब्रह्मसूत्रमस्ति ब्रह्ममीमांसा सूत्रम तथैव धर्ममीमांसा सूत्रमपि अस्ति। कर्म विषय मीमांसा अस्ति। अर्थात यदा कर्माणि सम्यक् ज्ञातानि तदा तत्र कः विधिः, कानि साधनानि, कथं करणीयं, तस्मिन् विषये अपि तत्र सूचनाः सन्ति। अतः सूत्रं यथा प्रथमं सूत्रम् अस्ति अथातो धर्ममीमांसा, अर्थात वेदानाम् अध्ययनं कृतं, वेदार्थ इतः परं धर्ममीमांसा करणीया। अर्थात कीदृशानि कर्माणि जीवनस्य कृते योग्यानि भवन्ति, किं प्राप्तुम् इच्छति, तदनुसारं किं करणीयं, केषां मन्त्राणाम् उपयोगः करणीयः, तत् सम्यक्तया ज्ञातव्यम्। अर्थः कः? पठित वेद वेदार्थः अधिकारी धर्ममीमांसां कुर्यात्। अर्थात यः वेदानाम् अध्ययनं कृतवान्, वेदार्थं सम्यक् जानाति, सः एव सम्यक् कर्माणि कर्तुम् अधिकारी अपि अस्ति। कस्मिन् विषये? धर्ममीमांसा विषये। यथा धर्ममीमांसा अस्ति अर्थात कार्याणि कुर्वन्नेव जीवनं यदा सः सम्यक् करोति, अंतःकरणं सर्वं शुद्धं भवति, शनैः शनैः सः जगतः स्वभावम् अवगच्छति, जन्म मृत्यु विषयं सर्वं चिन्तयति, तद् विषयकं चिन्तनं कृत्वा सः अग्रे निर्णयं करोति यत् अहं तु नित्यं सुखम् इच्छामि, नित्यं सुखम् अनित्य साधनेन न शक्यते, अतः तद् यदा चिन्तयति तदा सः तस्मिन् विषये प्रयासं करोति। पुनः कर्मयोग दृष्ट्या निष्काम भावनया तस्य जीवने दैवी संपत्तिः वर्धते। तस्मात् सः ब्रह्मचिन्तनार्थम् अधिकारी भवति। अतः ब्रह्मचिन्तनार्थं किम् आवश्यकं भवति? साधनचतुष्टय सम्पन्नः भवति, सः एव ब्रह्मचिन्तनाय अधिकारी भवति। वयं साधनचतुष्टयस्य विषये अग्रे चिन्तयिष्यामः। अतः यदा साधनचतुष्टय सम्पन्नः अभवत् तदा सः ब्रह्मजिज्ञासां कुर्यात्। तदर्थं भगवता वेदव्यासेन ब्रह्मसूत्रस्य निर्माणं कृतमस्ति। प्रथमं सूत्रमेव अस्ति अथातो ब्रह्मजिज्ञासा। अर्थात तस्य अर्थः एव अस्ति ब्रह्मजिज्ञासा करणीया इत्युक्ते आत्मेच्छा व्यवसीयताम्। तस्यैव अथातो ब्रह्मजिज्ञासायाः अर्थः एव अस्ति आत्मेच्छा व्यवसीयताम्। एतावता वेदाध्ययनं कृतं, सम्यक् कर्माणि अनुष्ठितानि, तानि कर्माणि कर्मयोग भावनया कृतानि, कर्मयोग भावनया सह निष्काम कर्मणा कार्यं कृतं, निष्काम भावनया कार्यं कृतं, तेन अंतःकरणस्य शुद्धि जाता। इदानीं भवसुखे यानि भवसुखस्य विषये याः कामनाः इच्छाः सन्ति तासां विषये सम्यक् विचारं कृत्वा तत्सर्वम् अनित्यम् अस्ति, ताः अनित्य इच्छाः त्यक्तव्याः, तत्सर्वं त्यक्तम्। इदानीं किं करणीयमस्ति? अथातो ब्रह्म जिज्ञासा। साधन चतुष्टय संपन्नः जातः भवान्, इतः परं ब्रह्म जिज्ञासां करोतु। तदर्थमस्ति आत्मेच्छा व्यवसीयताम्। तर्हि अत्र एतस्मिन् प्रकरणे सः एव विषयः अस्ति आत्मेच्छा व्यवसीयताम्। अस्तु, साधन चतुष्टयं किम्? आरम्भे उक्तं साधन चतुष्टय संपन्नः भवतु। तर्हि साधन चतुष्टयं किमस्ति? विवेकः, वैराग्यं, समाधि षट्क संपत्तिः, मुमुक्षुत्वम्, एतानि चत्वारि मिलित्वा चतुष्टयं। चत्वारि साधनानि मिलित्वा चतुष्टयमिति उच्यते। अतः साधन चतुष्टयं। यथा एकम् अनन्तरं द्वयम् अस्ति चेत्, यथा एकः बालकः, यदि द्वौ बालकौ स्तः तर्हि बालकद्वयम्, त्रयः बालकाः चेत् बालकत्रयम्, चत्वारः सन्ति चेत् बालकचतुष्टयम्। तथैव साधनानि चत्वारि सन्ति, अतः साधनचतुष्टयम्।
तो विवेकः, वैराग्यं, समाधि षट्क संपत्तिः, मुमुक्षुत्वम् इति चत्वारि साधनानि सन्ति। अस्तु, विवेकः इत्युक्ते किम्? नित्यानित्य वस्तु विवेकः। नित्यानित्य वस्तु विवेकः इत्युक्ते नित्यम् अनित्यम् इति वस्तु वस्तुनः प्रकारद्वयम् अस्ति। जगतः सर्वेपि विषयाः, सर्वाणि वस्तूनि अनित्यानि सन्ति, अर्थात् उत्पद्यन्ते पुनः नश्यन्ते, नश्यन्ति, तेषाम् अस्तित्वं तथैव अस्ति। अस्तु, परन्तु एकं वस्तु अस्ति, ईश्वर तत्वं, ब्रह्म, आत्मचैतन्यं, तद् नित्यमस्ति। अतः नित्य अनित्य इति द्वयोः विषये विवेकः करणीयः। अस्तु, तर्हि नित्यं किम् अनित्यं किम्? तदर्थमपि भगवान् भाष्यकारः तत्त्वबोधग्रन्थे वर्णयति। नित्यं वस्त्वेकं ब्रह्म, तद्व्यतिरिक्तं सर्वम् अनित्यमयमेव नित्यानित्य वस्तु विवेकः। नित्यं वस्तु एकं ब्रह्म, एकं ब्रह्म एव नित्यं वस्तु अस्ति। तद्व्यतिरिक्तम् अर्थात् ब्रह्म त्यक्त्वा अन्यत् सर्वम्, आत्मानं त्यक्त्वा अन्यत् सर्वं यत्किमपि अस्ति तत्सर्वम् अनात्मा, अनात्मजगति, सर्वम् अनित्यमेव। अस्तु, वैराग्यम् इत्युक्ते किम्? वैराग्यस्य अर्थः अस्ति इहामुत्रार्थ फलभोग विरागः। इह इह इत्युक्ते अस्मिन् लोके, अस्मिन् संसारे, अस्मिन् जगति। अमुत्र, अमुत्र इत्युक्ते इह लोकं त्यक्त्वा अन्य लोकेषु, स्वर्गादि लोकेषु। इह अमुत्र अर्थ फलभोग विरागः। अर्थ इत्युक्ते विषयः, विषयः, विषयस्य फलं, फलस्य भोगः। उदाहरणं यथा स्वर्गः, स्वर्गप्राप्तिः इति स्वर्गप्राप्तेः विषयः स्वर्गः, स्वर्गस्य फलं, फलस्य भोगः, भोगं करोति चेत् पुनः संसारे एव तिष्ठति। अतः तेषु विरागः, विरागः इत्युक्ते वैराग्यं। विगतः रागः यस्मात् सः विरागः, षष्ठी तत्पुरुषसमासः। वैराग्यं, वैराग्यस्य अर्थः अस्ति। अस्तु, वैराग्यम् एतस्य कः अर्थः इति? इह, इह इत्युक्ते इह अर्थात् स्रक् चन्दन वनितादिषु। भगवान् शंकराचार्यः वदति स्रक् चन्दन वनितादिषु। स्रक् इत्युक्ते माला, चन्दन, चन्दनम् इत्युक्ते तिलकम् इत्यादिकम्, अर्थात् बहु विविध रूपमालाः, विविधानि तिलकानि, ऊर्ध्वपुण्डं, त्रिपुण्डं, मेकपुण्डं, गोलपुण्डं इत्यादि बहूनि तिलकानि सन्ति। केषाञ्चन तिलकेषु एव आसक्तिः, तिलकं गतं चेत् पुनः तिलकं स्थापनीयम्। एतत् सर्वमस्ति ब्राह्मणानां कृते अथवा साधूनां, सन्यासिनां कृते अथवा तादृश अन्यजनानां कृते, परन्तु तस्मिन् अपि वैराग्यं प्राप्तव्यम्। अर्थात् तस्य मोहः, तस्मिन् रागः न भवेत्। स्रक् चन्दन वनिता, वनिता इत्युक्ते स्त्री इत्यादिषु। तत्र इह एतस्य अर्थः अस्ति एतस्मिन् लोके विद्यमानम् एतत् सर्वमेव सुखमिति उच्यते। अतः तेषु सुखेषु अमुत्र इत्युक्ते स्वर्गभोगेषु इच्छाराहित्यमेव। इह इह अमुत्रार्थ फलभोग विरागः तस्य अर्थः अस्ति। अस्तु, समाधि षट्क संपत्तिः इत्युक्ते किम्? तो समाधि षट्क संपत्तिः, शम आदि, शमः आदौ येषां ते अथवा सह समाधिः, बराबर। तो शम आदौ, शम यस्य आरंभे अस्ति, षट् प्रकारिका संपत्ति अस्ति। शम, दम, उपरतिः, तितिक्षा, श्रद्धा, समाधानम् इति षट् संपत्ति अस्ति। शम, दम, उपरतिः, तितिक्षा, श्रद्धा, समाधानम्। तो शमः इत्युक्ते किम्? शमः इत्युक्ते अंतरिंद्रिय निग्रहः, अर्थात मन बुद्धि
इत्यादि अंतरिंद्रियाणि सन्ति, तेषु अंतरिंद्रियेषु निग्रहः भवतु, अर्थात अस्माकं कंट्रोल भवतु। बुद्धिः अस्माकम् उपरि राज्यं न करोतु, परन्तु वयं यथा इच्छामः तथा बुद्धेः उपयोगः। यदा किमपि चिन्तनीयमस्ति तदानीम् अस्माकम् इच्छानुगुणं बुद्धिः कार्यं करोतु, बुद्धिः अस्मान् सर्वत्र न नर्तयतु। अंतरिंद्रिय निग्रह, बाह्येन्द्रिय निग्रह अस्ति दमः, अर्थात कर्मेन्द्रियादीनाम् उपरि निग्रह। भगवान् बुद्धः यदा विहारं करोति स्म तदा एकस्मिन् दिने सः हस्तद्वयम् एवमेव शरीरेण सह सम्यक् यथा बन्धनं कृत्वा स्थापयति कोऽपि तथा स्थापितवान्, तथा चलनं कृतवान्। तदानीं तस्य ये शिष्याः आसन् तेषु एकः पृष्टवान्, अद्य एवं किमर्थं भगवता कृतमिति। तदा भगवान् बुद्धः वदति, एतस्मात् किञ्चित् कालपूर्वं मम हस्तः अनवधानेन बहु वेगेन लेफ्ट राइट अथवा पुरतः पृष्ठतः करोति स्म। एवं चलनं भवति किल, एवं प्रकारेण यथा एवं कुर्मः चलनसमये एवं गच्छति स्म। अतः अहं हस्तयोः निग्रहं कर्तुं, तद् द्वौ अपि कंट्रोल कर्तुम् एवं कृतवान्। कः अर्थः? भगवान् बुद्धः अभिप्रायम् उक्तवान्, अस्माकं शरीरस्य एकः अपि भागः अस्माकं अवधानात् बहिः न भवेत्। बहु महत्वपूर्णः अंशः अस्ति। सामान्यतः किं भवति, केचन जनाः आसन्दे उपविष्टाः भवन्ति, अनन्तरम् उपविश्य पादसञ्चारं कुर्वन्ति, पादं चालयन्ति। मम बहुवारम् अनुभवः अस्ति। अहम् एर्पोर्ट् यदा गच्छामि तदा आसन्द जनत्रयस्य सुविधायुक्तः आसन्दः भवति, बेंच। तत्र कश्चन आगत्य, अहं तु शान्ततया उपविष्टः अस्मि, किञ्चित् पठन् अस्मि पुस्तकं, कश्चन आगत्य किमपि शृणोति अथवा पठति, मोबाइल पश्यति वा किमपि, अथवा लैपटॉप कार्यं करोति। तदानीं सः एकं पादं सम्यक् चालयति, सञ्चारं करोति। तस्मात् कारणात् सः सञ्चालयत्, पादं सञ्चालयति इत्युक्ते यथा चिन्तय हस्तः एवं पादम् एवं चालयन् भवति, तस्मात् सम्पूर्णं बेंच अपि कम्पते। अनन्तरम् उपवेष्टुं न शक्यते, अहं स्थानं परिवर्त्य अन्यत्र गच्छामि इति मम स्थितिः भवति। अर्थः कः अस्ति? सः पादं, तस्य पादः सञ्चरति इति तस्य ज्ञानं नास्ति, सः न जानाति। तथा स्थितिः न भवेत्। केषाञ्चन हस्तः मोबाइल स्वीकृत्य वार्तालापं कुर्वन् अस्ति, अनन्तरं मोबाइल मध्ये सूचयति एवं गच्छतु, अग्रे गच्छतु, वामतः गच्छतु। मोबाइल द्वारा वार्तालापं करोति, जनः कुत्रचित् अस्ति, कस्मिन् देशे कस्मिन् नगरे, सः भवतः हस्तं कथं द्रष्टुं शक्नोति, परन्तु तस्य कृते हस्तनिरीक्षणं करोति। एतत् किमस्ति? अनवधानम् अस्ति। एवं यदा वाक्यानि वदामः तदानीं मुखतः कः शब्दः निस्सरति तदपि स्मरणे न भवति। कोऽपि यदा वदति, भवान् एवम् उक्तवान्, एवम् उक्तवान् वा, अरे रे रे, अहं न ज्ञातवान्, न जानाति, कारणं तस्य तस्मिन् अवधानं नास्ति। भगवतः बुद्धस्य कथनं किमस्ति? अस्माकं प्रत्येक इन्द्रियाणां व्यवहारः यदा अस्ति तदा तस्मिन् समये कः पदार्थः, केचन भोजनं कुर्वन् भवन्ति, अनन्तरं भोजनसमये मुखे किं गतमिति न जानति, अनन्तरम् अरे रे रे तदागतं। हस्तात् यदा स्वीकरोति, मरीचिकां न इच्छति चेत् हस्तस्वीकरणसमये मरीचिकाम् अपसारयतु, परन्तु न पश्यति, अनन्तरं पश्यति। कारणं किमस्ति? इन्द्रियाणां कार्येषु तस्य अवधानं नास्ति। एतद् बहु इम्पोर्टेण्ट् वस्तु अस्ति। एतद् नास्ति चेत् साधनायाम् आत्मचिन्तनं कर्तुं न शक्यते। नेत्रे निमील्य उपविशामः चेत् चिन्तनं न भवति। अनन्तरं मनः कुत्रचित् गमिष्यति, इन्द्रियाणि किमपि, हस्तः किमपि करिष्यति। अतः दमः इत्युक्ते
बाह्य इन्द्रियाणाम् उपरि अस्माकं कंट्रोल निग्रह बाह्येन्द्रिय निग्रहः उपरतिः उपरतिः इत्युक्ते प्रपंचेभ्यः उपरमणम् अर्थात बहु प्रसिद्धम् उदाहरणम् अस्ति माता पूजां कुर्वती अस्ति विष्णवे नमः ओं नारायणाय नमः एकमेकं पुष्पम् अर्पयन्ती अस्ति तस्मिन् समये उच्चैः वदति बालिकां वा पुत्रवधूं वा कमपि अरे गच्छतु तत्र पाकशालायां दुग्धं स्थापितम् अस्ति पश्यतु दुग्धं बहिर्न गच्छेत् क्वथनं भवति तदा अतिक्वथनं न भवेत् पूजायाः समये दुग्धस्य स्मरणं भवति तत्र उच्चैः वदति किमस्ति एतत् बाह्य इदानीं पूजा समये पूजां करोतु बाह्य प्रपञ्चस्य विषये किमर्थं स्मरति स्मरणं करोति गमनात् पूर्वम् एकवारं सूचयित्वा गच्छतु पर्याप्तमस्ति पुनः मध्ये अलार्म दातुं का आवश्यकता अस्ति परन्तु प्रपञ्चेषु मनः सर्वत्र अटति तदर्थं किमुच्यते बाह्य प्रपञ्चेभ्यः बहूनि कार्याणि सन्ति तानि कार्याणि भवतु जगति संसारे जायमानानि सन्ति भवन्तु तद्विषये अस्माकं मनः वारं वारं तत्र न गच्छतु इति उपरमणम् उपरतिः तितिक्षा शीतोष्णादि द्वन्द्व सहिष्णुत्वम् इदानीं भारते उष्णकालः अस्ति दशवारं वदामः बहु उष्णमस्ति बहु उष्णमस्ति बहु उष्णमस्ति तदा 10 डिग्री उष्णता न्यूनं भविष्यति किल न्यूनं भवेत् किल 10 डिग्री न भवति शतवारं वदतु बहु उष्णमस्ति तेन किं प्रयोजनं वृथा मनसः एव एकं चाञ्चल्यम् अशान्तिः तेन उष्णता न्यूना न भवति अर्थात् तात्पर्यं किमस्ति शीतम् उष्णम् एतद् यत् किमपि अस्ति तत्र सोढुम् अस्माकं समानदृष्टिः भवेत् शीतं बहु अस्ति व्यवस्था अस्ति व्यवस्थां स्वीकृत्य उपविशतु ध्यानं करोतु व्यवस्था नास्ति तर्हि या व्यवस्था अस्ति सा व्यवस्था भवेत् अधिकमस्ति तत्र चिन्तयतु शीतमस्ति कदा पर्यन्तं भविष्यति आगमपायी अस्ति आगच्छति गमिष्यति शरीरं किमस्ति अहं तु असङ्गः शीतेन सह मम कः सङ्गः नास्ति तिष्ठतु किञ्चित् कालं शीतस्य अनुभूतिरपि गमिष्यति उष्णस्य अनुभूतिरपि अर्थात् सुखे दुःखे अथवा यथा सुख दुःखं शीतम् उष्णम् इति सर्वम् उच्यते द्वन्द्वम् एवं यदा द्वन्द्वम् इत्युक्ते मानसिक स्थितिः भवति यदा अस्ति तदा तत्र समान अवस्था अस्माभिः प्राप्तव्या अतः शीते शीतोष्णादि द्वन्द्व सहिष्णुत्वमेव अस्ति तितिक्षा श्रद्धा इत्युक्ते किं गुरु वेदांत वाक्येषु विश्वासः इति श्रद्धा समाधानम् इत्युक्ते किं चित्तैकाग्रता समाधानं तदेव उच्यते यदा मनसि एकाग्रता सम्पाद्यते तदानीमेव शान्तिः भवति यदा मनः भिन्न भिन्न चिन्तनेषु भिन्न भिन्न विचारेषु विचाराः अपि रागद्वेषात्मकाः भवन्ति सर्वत्र अटति तदानीं मनसि शान्तिः न भवति सर्वान् विचारान् एकवारं त्यक्त्वा उपविशतु शान्तिः अतः समाधानम् इत्युक्ते चित्तैकाग्रता एतदस्ति साधन चतुष्टयम् यस्य समीपे साधन चतुष्टयम् अस्ति सः आत्मचिन्तनं कर्तुं शक्नोति अतः साधन चतुष्टय पर्यन्तं 6 सूत्राणां कार्याणि आसन् सप्तमे सूत्रे अस्ति आत्मेच्छा व्यवसीयताम् अस्तु इदानीं द्वित्राणि उदाहरणानि किञ्चित् चिन्तयित्वा एतस्मिन् विषये कीदृशानि विघ्नानि आगच्छन्ति तद् विषये किञ्चित् विचारं कुर्मः यथा पूर्वम् उक्तं क्रमशः वेदोक्त कर्माणि सन्ति कर्माणि कुर्मः तेषां कर्तुं प्रकाराः सन्ति सकामरूपेण निष्कामरूपेण अन्तः शुद्ध्यर्थं भिन्न भिन्न रूपेण एतत् सर्वं कृत्वा वयं एतावता आगताः सन्ति परन्तु अत्र कथं स्थितिः भवति
का परिस्थिति आगच्छति तस्य कानिचन उदाहरणानि यदि वयं पश्यामः तदा अधिकं स्पष्टं भवति। एकं याज्ञवल्क्यः ऋषिः आसीत्। सः बृहदारण्यकं बृहदारण्यकमन्त्राणां द्रष्टा याज्ञवल्क्यः। तस्य पत्नी द्वयं का मैत्रेयी द्वितीया कात्यायनी। मैत्रेयी ज्येष्ठा आसीत्, कात्यायनी कनिष्ठा आसीत्। आश्रम जीवने बहवः शिष्याः, बहु बृहत् गुरुकुलं, धेन्वः, अर्थात जीव आश्रमे ब्रह्मचारिणां कृते सर्वेषां कृते जीवितुं पर्याप्त व्यवस्था तेन विद्या माध्यमेन अर्जिता आसीत्। सर्वं सम्यक् प्रचलति स्म। एवं तस्य जीवनस्य यदा विद्याभ्यासानन्तरं गृहस्थाश्रमं प्रविश्य गृहस्थाश्रमकालः समाप्तः, अनन्तरं सः एकान्तवासम् एकान्तेन जीवनं कृत्वा अन्ततो गत्वा सः सन्यासाश्रमं प्रति यदा प्रविशन् आसीत् तदा सः सम्पत्तेः विभागं करोति। पत्नी द्वयमस्ति, अतः सम्पत्तेः अर्धभागः ज्येष्ठा पत्नी मैत्रेयी तस्याः कृते, पुनरर्धभागः कनिष्ठा पत्नी कात्यायनी तस्याः कृते। यदा सः भागं कृत्वा सः उक्तवान्, कात्यायन्याः तु विषयेषु आसक्तिः आसीत्, अतः बहु प्रश्नः न अभवत्, परन्तु मैत्रेयी बहु बुद्धिमती आसीत्। गार्गी, मैत्रेयी इत्यादि वेदेषु वयं नामानि शृणुमः किल। सा मैत्रेयी प्रश्नं कृतवती, एतावन्ति वर्षाणि अस्माकं जीवनम् अहं भवन्तं पश्यन्ती अस्मि, सर्वमपि सुखमस्ति, कष्टं किमपि नास्ति, तथापि भवान् सर्वं त्यक्त्वा इदानीं कुत्र गच्छन् अस्ति? तादृशं किं भवान् दृष्टवान् सर्वं त्यक्त्वा गच्छन् अस्ति? तस्मिन् समये याज्ञवल्क्यः वदति, एतावता ब्रह्मोपदेशं कुर्वन् आसम्, इदानीं मम कालः आगतः, मया सन्यासं स्वीकृत्य इदानीं केवलं ब्रह्मणि स्थातव्यम्। ब्रह्मणि स्थातव्यम् इत्युक्ते अन्यानि सर्वाणि कार्याणि सर्वकर्मणां त्यागं कृत्वा इदानीं पठनं पाठनम् इत्यादि सर्वमपि यदस्ति सर्वमपि त्यक्त्वा, बहु किमपि नासीत्, गुरुकुलस्य सः कुलपतिः एव, परन्तु सर्वं त्यक्त्वा इदानीं केवलम् अहं नेत्रे निमील्य आत्मनः स्थितिः या अस्ति केवलं तां स्थितिं प्राप्य एव स्थातुम् इच्छामि, अन्यत् किमपि नास्ति। अर्थात् अहर्निशं केवलं ब्रह्मात्मैक्यचिन्तनमेव यत् मम स्वरूपमस्ति। तदा तस्याः प्रश्नः अभवत्, तादृशं तत् किम् अस्ति इति वदतु, अहं न अवगच्छामि। तस्मिन् समये सः वदति, आत्मावारे द्रष्टव्यः, श्रोतव्यो, मन्तव्यो, निदिध्यासितव्यः। अरे इत्युक्ते हे मैत्रेयी, आत्मा द्रष्टव्यः, अर्थात् आत्मा कः इति सम्यक्तया ज्ञातव्यं भवति। तद् ज्ञातुं साधनानि सन्ति, श्रवणं, मननं, निदिध्यासनं। श्रवणम् इत्युक्ते शास्त्रश्रवणम्, उपनिषदादीनां श्रवणं। मननम् इत्युक्ते यद् श्रुतं तस्मिन् विषये अधिकाधिकं चिन्तनं करणीयं। यदि कुत्रापि संशयः अस्ति तर्हि संशयस्य निवृत्तिः। श्रवणम् अर्थात् ज्ञानं, ज्ञानप्राप्तिः। ज्ञानं प्राप्य तस्मिन् विषये यदि संशयः अस्ति तर्हि संशयनिवृत्तिः इत्युक्ते मननम्। अनन्तरं निदिध्यासनं। निदिध्यासनम् इत्युक्ते विपर्ये निवृत्तिः। विपर्ये निवृत्तिः इत्युक्ते चित्ते अस्माकं मनसि मनः, बुद्धि, चित्तम्, अहङ्कारः इति चत्वारः भागाः सन्ति। तत्र चित्तं, चित्ते इत्युक्ते सर्वविध व्यवहाराणाम् एतस्मिन् जीवने कृतं, पूर्वजीवने कृतं बहुविध अनुभवाः तत्र, यथा
पेन ड्राइव मध्ये हार्ड ड्राइव मध्ये सर्वं रक्षितं भवति तथैव रक्षितं भवति चित्ते अन्तःकरणस्य एकस्मिन् भागे। यदा शान्ततया उपविशामः तदा तत् सर्वं यद् रक्षितमस्ति तस्मिन् रक्षितेषु यस्मिन् विषये अस्माकम् आसक्तिः अस्ति सः विषयः बहिरागच्छति वारं वारम्। अतः यदा बहिरागच्छति ध्यानसमये सामान्यम् अनुभवं वदामि, यदा कोऽपि जपं करोति तस्मिन् समये एव तस्य गृहस्य सर्वाणि कार्याणि स्मरणे आगच्छति। एतद् विस्मृतवती अथवा विस्मृतवान्, एतत् कर्तव्यमस्ति, तत् कर्तव्यमस्ति, तत्र गन्तव्यमस्ति, एतस्य सम्पर्कः करणीयः, जपसमये आगच्छति। यदा ध्यानं करोति तदानीं तु अधिकं मनः अनुक्षणं कार्येषु गच्छति। कारणं स्मृतौ सर्वं यत् स्थापितमस्ति तदेव वारं वारं कूर्दनं कृत्वा बहिरागच्छति। अनन्तरं तत्रैव मनः वारं वारं तं विषयं स्वीकृत्य अटति, एतत् करणीयं, बुद्धिरपि तदेव चिन्तयति। अतः एतत् सर्वमस्ति विपर्ययः, संस्कारः, अर्थात् पूर्वसंस्काराणामपि निवृत्तिः चिन्तनद्वारा करणीयं। ध्यानेन एकमात्रं चिन्तनम् ईश्वरस्य करणीयं भवति। तदेव अस्ति निदिध्यासनम्, अर्थात् एकेन शब्देन वदामः चेत् ध्यानम्, तदेव निदिध्यासनम् अस्ति। अतः श्रवणं मननं निदिध्यासनं करणीयं। तदा मैत्रेयी बहु उत्सुका अभवत्। सा उक्तवती, यदि आत्मानम् अर्थात् तत् किमपि विशिष्टमस्ति तत् प्राप्तुं भवान् सम्पत्तिः सर्वं त्यक्त्वा गच्छति, सर्वाः त्यक्त्वा गच्छति, तर्हि अहं सम्पत्तिः स्वीकृत्य किं करिष्यामि? येनाहं सुखी न स्याम् तेनाहं किं कुर्याम्, येनाहम् अमृता न स्याम् तेनाहं किं कुर्याम्। अर्थात यत् प्राप्य अहम अमृता न भवामि, अर्थात अमरण धर्म न भवामि, तत् स्वीकृत्य अहं किं करिष्यामि। सम्पत्तिषु अमृतत्वं नास्ति, भवान् सर्वं दत्त्वा गच्छति, तस्य किं प्रयोजनम् इति। एवं यदा उक्तं तदा मैत्रेयी यदा प्रार्थितवती तदा याज्ञवल्क्यः उपदेशस्य आरम्भं करोति। तदा बहु सम्यक् अस्ति, कदाचित् अवसरं प्राप्य पठिष्यामः। बहु किञ्चित् एकं हाइलाइट वदामि। आत्मनस्तु कामाय सर्वं प्रियं भवति, न तु पत्युः कामाय पतिः प्रियः भवति। एवमेकमेकं, न तु पत्न्याः कामाय पत्नी प्रिया भवति, न तु पुत्रस्य कामाय पुत्रः प्रियः भवति, न तु सम्पत्तेः कामाय सम्पत्तिः प्रिया भवति। सर्वमेकमेकं गणयति। किं वदति? आत्मनस्तु कामाय सर्वं प्रियं भवति। अर्थात अस्माकं एषा एतद्यत् वयं स्मः किल, अस्माकम् आत्मा तस्य कामाय अर्थात तस्य इच्छानुसारं तस्य प्रियत्वं यदस्ति, अतः तस्य प्रियत्वस्य अपेक्षानुगुणमेव अन्यत् किमपि वस्तु प्रियं भवति। बहु सिंपल उदाहरणं दत्त्वा अग्रे गच्छामि। उदाहरणं यथा चिन्तयतु, जीवने सर्वाधिकः प्रियः प्रीतिपात्रं यदि किमपि अस्ति, अनन्तरं तस्य मुखम् अदृष्ट्वा जीवितुं न शक्यते इति चिन्तयतु। पुनः तदेव प्रीतिपात्रं पुरतः अस्ति, विद्यमानम् अस्ति। इदानीं दूरं न गच्छतु इति वदामः। अस्तु, कदा पर्यन्तम् एवमेव मुखं दृष्ट्वा उपवेष्टुं शक्यते? एकदिनं, दिनद्वयं, दिनत्रयं, निद्रापि न कृता, सततं निर्निमेषं कदा पर्यन्तं स्थातुं शक्नुमः? अनन्तरम् एकः कालः आगमिष्यति यदा वयं वदामः इदानीं गच्छतु, मम बहु निद्रा अस्ति, अहं निद्रां करोमि। अर्थात् निद्रा आगता अस्ति। निद्रा कस्य प्रिया अस्ति? आत्मनः। आत्मा इदानीं निद्रां कर्तुम् इच्छति, सुखेन स्थातुम् इच्छति मम। अतः मम निद्रानिमित्तं भवतः मुखे यत् सुखम् अहं पश्यामि स्म, तत् सुखम् इदानीं गौणम् अस्ति, सेकेंडरी अस्ति, ततोपि प्रमुखम् अस्ति निद्रा। एवं सामान्यम् उदाहरणं यदि वयं चिन्तयामः, तेन ज्ञायते यत् सर्वाधिकं प्रियं किम् अस्ति। कोऽपि यदि चिन्तयतु, कैजुअली आत्महत्यामपि यदि करोति, तर्हि एतत् कृत्वा अहं सर्वविध चिन्तामुक्तः भवामि इति चिन्तयित्वा स्वात्मानं
एतस्मात् कष्टात् अथवा कष्टेभ्यः अहम् इदानीं बहिर्स्वीकरोमि इति चिन्तयित्वा, अर्थात् एतद् अहं यदि प्राणान् त्यजामि चेत् अहं कष्टमुक्तः भवामि इति विचिन्त्य एव सः आत्महत्यां करोति। अर्थात् तस्मिन्नपि सुखमस्ति। कोऽपि आदिनं बहु कार्यं करोति, कार्यं कृत्वा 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 बहु कष्टं प्राप्नोति, परन्तु तेन कष्टेन कस्यचित् कृते सः किमपि आनीय ददाति, सः प्रसन्नः अथवा सा प्रसन्ना भवति, तस्याः प्रसन्नतायाम् एतस्य प्रसन्नता अस्ति। अतः स्वस्य प्रसन्नतायाः पूर्त्यर्थमेव अन्यः अपि प्रसन्नः तिष्ठति इति आहत्य तस्य एक्टिविटी अस्ति। एवं सर्वविध कार्याणां विषये पश्यामः चेत् एतत् स्पष्टं भवति, आत्मनः सुखमेव प्रमुखमस्ति। तदर्थम् एव अहं दुःखम् अनुभविष्यामि यदि पुरतः विद्यमानस्य दुःखं भविष्यति। अतः पुरतः विद्यमानः कथमपि दुःखं न प्राप्नोतु, तेनैव मम सुखं भविष्यति। अतः मम सुखार्थं पुरतः विद्यमानस्य दुःखस्य निवृत्त्यर्थम् अहं प्रयासं करोमि। आहत्य सर्वेषु अपि कार्येषु मम सुखमिति अपेक्षितमस्ति। एतस्मात् एव आरम्भः भवति, अर्थात् प्रमुखं तद् शास्त्रस्य चिन्तनमस्ति। समयं प्राप्य बृहत् चिन्तनं कुर्मः। तात्पर्यम् एतद् एव अस्ति, एतदेव ज्ञातव्यं यत् सर्वपदार्थेषु सर्ववस्तुषु यत्किमपि अस्ति तेषु प्रमुखः तु आत्मा एव अस्ति। आत्मनः सुखार्थम् एव सर्वविध प्रवृत्तिः अस्ति इति एकम्। द्वितीयं, यदा आत्मेच्छा अर्थात आत्मानं द्रष्टुं ज्ञातुं यदा प्रवृत्तिः भवति तदा तस्मिन् समये स्थिरता अपि आवश्यकी अस्ति। सामान्यतः किमस्ति, जनाः वेदान्तकक्षां गच्छन्ति, किमपि कानिचन दिनानि वर्षं वर्षद्वयं पठित्वा अनन्तरं पुनः अस्तु पर्याप्तं त्यक्त्वा गच्छन्ति। पुनः कथंचिदपि बहूनि कार्याणि सम्यक् विचिन्त्य कृत्वा पार्श्वे स्थापयित्वा अथवा प्लानिंग द्वारा समयं निष्कास्य कृतम् अनन्तरं किञ्चित् कुत्रचित् एकं किमपि प्राप्तुं विशेष इच्छा अभवत्, तदर्थं सर्वं त्यक्त्वा पुनः संसारे गतः। अर्थात् कोऽपि कूपस्य खननं करोति, 10 फुट 10 पाद परिमितं खननं कृत्वा अनन्तरं पुनः त्यक्त्वा गच्छति। वर्षाकाले वृष्टि यदा भवति मृत्तिका पुनः पूर्णा भवति, गतं। वर्षद्वयस्य अनन्तरं पुनः खननं करोति, 10 फुट 10 पाद परिमितं कृत्वा पुनः गच्छति, पुनः सर्वं समानं भवति। अस्माकं मनः वारं वारं वयं मनसि या वैचारिक अस्वच्छता अस्ति तत् स्वच्छं कृत्वा किञ्चित् एकां स्थितिम् आनयामः, अनन्तरं पुनः गच्छामः, तेन पुनः सर्वं नष्टं भवति। गजस्नानमेव अस्माकं वेदान्तश्रवणं भवति। यदा गजः स्नानं कृत्वा पुनः धूलिं स्थापयति तद्वत्। अतः कथम् एतद् भवति, तदर्थं कीदृशी अस्माकं स्थितिः भवेत्। अहं गतकक्षायामपि उक्तवान् आसं, नचिकेतसः एका कथा आसीत्। नचिकेता यमराजसमीपं गतवान्, रात्रित्रयं तत्र उषितवान् नचिकेता। अतः यमराजः वरत्रयं पृष्टवान्। तदा प्रथमं वरं सः पितुः मनसः शान्तिः भवेत्, अर्थात् पितुः सुखमिति प्रथमं कर्तव्यं तत् कृतवान्। द्वितीयं कर्तव्यम् अस्माकं सर्वेषां कर्तव्यं कथमिति चिन्तयामः। अस्माकं प्रथमं कर्तव्यम् अस्ति माता पिता तयोः सेवा, तयोः सुखम्। द्वितीयं कर्तव्यमस्ति समाजस्य सुखम्, अस्माकं पार्श्वे ये सन्ति तेपि सुखिनः भवन्तु, तेषां कृते किं करणीयम्। तृतीयम् अस्ति, अर्थात् तृतीयक्रमे आगच्छति मम सुखम्। तदर्थमेव नचिकेता प्रथमं पितुः सुखार्थं मनसः शान्त्यर्थं सः प्रथमं वरं याचितवान्। द्वितीयं वरं समग्र समाजस्य कृते याचितवान्। नाचिकेत विद्या, अर्थात विद्यायाः नाम्ना नाचिकेत विद्या यमराजस्य आशीर्वादेन अभवत्। तदनन्तरं तृतीयं वरं सः स्वस्य कृते याचितवान्, आत्मेच्छा।
आत्मज्ञानम। तदा तृतीयं वरं यदा याचितवान् तदा यमराजस्य मस्तिष्कं किञ्चित् विचलितम् अभवत्। एषः बालः वा किं वा एतां विद्यां यमराजः चिन्तयति अहं सम्यक् ब्रह्मज्ञानं प्राप्य मम किञ्चित् उत्तम लोकम उत्तम स्थानं प्राप्तुं यमराजः भवितुम् इच्छा न गता, अतः अहं यमराजः अभवम्। तदर्थं न चेत् अहम् इदानीं मुक्तः अभविष्यं, परन्तु मुक्तः नास्मि। एषः बालः इदानीं बालबुद्धिः वा किं वा इति, अतः बहुविधं तस्मै लोभं ददाति। एतद् ददामि, भवतः कृते अहं सुखं तावत् सुखं ददामि। किं किं ददाति इति एकवारं पश्यामः चेत् अस्माकमपि सर्वेषां बहु आश्चर्यं भवति यत् यमराजः किं किं यच्छन् अस्ति। परन्तु नचिकेता तथा न करोति खलु। सः किं वदति? शतायुषः पुत्रपौत्रान् वृणीष्व। हे नचिकेता, अस्ति अस्माकम् अत्र श्लोकः, नचिकेतसा ब्रह्माण्ड सुखं त्यक्त्वा आत्मेच्छा एव। अस्तु, शतायुषः पुत्रपौत्रान् वृणीष्व, बहून् पशून् हस्तिहिरण्यमश्वान्, भूमेर्महादायतनं वृणीष्व, स्वयं च जीव शरदो यावदिच्छसि। सः वदति, हे नचिकेत, एतत् त्यजतु। हे नचिकेतः, एतं वरं भवान् त्यजतु। एतं वरं प्राप्य भवान् किं करिष्यति? सर्वं त्यक्तव्यं भवति, सर्वं सुखं गच्छति। तस्य अपेक्षा अहं किं किं ददामि इति चिन्तयतु। शतायुषः पुत्रपौत्रान्, अर्थात् भवान् एकं पुत्रं न, यावदिच्छति तावतः पुत्रान् भवान् स्वीकरोतु। पुनः पुत्रः यदि जन्म प्राप्य 10-15 वर्षेषु यदि मरणं प्राप्नोति, 50 वर्षेषु यदि मरणं प्राप्नोति, कः लाभः? 100 वर्षाणि ते जीविष्यन्ति, तथा पुत्रान् स्वीकरोतु, है न? तावदेव न, कारणं सः यदा एकमेकं यच्छन् अस्ति, नचिकेतसः मुखसि कापि प्रसन्नता नास्ति, सः एतत् सर्वं न इच्छति। अतः केवलं पुत्रान् न, पौत्रान् अपि स्वीकरोतु, पुत्रपौत्रान् स्वीकरोतु। अस्तु, किं किं? बहून् पशून्, पशु इत्युक्ते सम्पत्ति, धेनवः, अश्वाः, गजाः इति। अतः पशून्, हस्ति, अश्वान्, हिरण्यं, हिरण्यम् इत्युक्ते सुवर्णं, सम्पत्ति इत्यादिकं, यावदिच्छति स्वीकरोतु, यावदिच्छति स्वीकरोतु। तावदेव न, यदि इतोपि भवान् सन्तुष्टः नास्ति तर्हि भूमेः महदायतनं स्वीकरोति, अर्थात् पृथिव्याः एकं विशालं खण्डं ददामि। केवलं भारतं न, भवान् इच्छति चेत् अमेरिका पर्यन्तं स्वीकरोतु, सर्वं ददामि। यदिच्छति वृणीष्व, स्वयं स्वीकरोतु। तावदेव न, भवान् एतत् सर्वं स्वीकरोति, परन्तु यदि स्वयं न जीवति चेत् कः लाभः? अतः भवान् यावदिच्छति जीव, शरदो यावदिच्छसि, अर्थात् यावदिच्छति। शरदः इत्युक्ते एक शरद ऋतुपर्यन्तम् एकवर्षम्, अतः शरदः इत्युक्ते एकवर्षमिति पर्यायः। भवान् यावदिच्छति तावत् जीवतु, तावत् जीवनं करोतु। निष्कण्टकं जीवनं भवता, किमपि कष्टं किमपि जीवने न भवेत्, तथा अहं सर्वं ददामि। तावदेव न, कारणं नचिकेता किमपि न वदति, केवलं मौनमेव। तदा एतत् तुल्यं यदि मन्यसे वरं वृणीष्व वित्तं चिरजीविकां च। अर्थात् यदि भवान् एतद् यत् तृतीयं वरदानम् इष्टवान् अस्ति, यदि एतत् समानं किमपि अन्यत् वरदानं भवान् चिन्तयति तर्हि स्वीकरोतु, तदपि ददामि। किं किं? यदिच्छति वृत्तं, चिरजीविकां, किमपि। अस्तु, महाभूमौ नचिकेतस्त्वमेधि। हे नचिकेतः, त्वम् एतस्मिन् भूमण्डले एधि सुखेन तिष्ठतु, राज्यं करोतु, कामानां त्वः कामभाजं करोमि। तावदेव न, भवान् यदि कामनां करोति, एतत् वस्तु आवश्यकं, तर्हि वस्तु यथा स्वर्गलोके कामधेनु अस्ति अथवा कल्पवृक्षः अस्ति, कल्पवृक्षस्य अधः उपविश्य मनसि चिन्तयतु एतद् आवश्यकं, तस्मिन् समये एव तद् वस्तु उपस्थितं। तथैव भवान् केवलं चिन्तनं करोतु, वस्तु भवतः समीपे भविष्यति, तावत् सामर्थ्यं भवते ददामि।
पश्यतु आत्मज्ञानं प्राप्य किं करिष्यति आत्मज्ञानं प्राप्य भवान् तत्सर्वं प्राप्तुं न शक्नोति परन्तु एतत् आं भवते तथा ददामि सर्वं प्राप्तुं शक्नोति ये कामा दुर्लभा मृत्युलोके ये कामाः दुर्लभाः सन्ति तान् सर्वानपि कामान् छन्दतः स्वतन्त्रतया प्रार्थयस्व किम् इच्छति इति वदतु भवान् केवलम् इच्छां दर्शयतु अहं ददामि इदानीमेव अस्तु नचिकेता किमपि न वदति तदा सः चिन्तितवान् इतोपि किञ्चित् लोभं ददामि अतः सः स्वस्य राजसभायां नर्तक्यः गायकाः वादकाः एते सर्वे बहवः इत्युक्ते अप्सरसः आसन् तान् सर्वान् इमा रामाः सरथाः अर्थात् इमा रामाः इत्युक्ते अप्सरसः सुन्दर्यः सन्ति बहव्यः सरथाः रथसहितं ददामि एवमेव न अहम् इदानीं भवान् इच्छति 10 15 50 जनान् स्वीकरोतु परन्तु कथं नेष्यति रथ अहं रथमपि ददामि आकाशमार्गेण गन्तुं शक्नोति तथा अहं रथान् ददामि सरथ सतूर्य केवलम् एवमेव नयति चेत् किं भवति तत्र वाद्यमपि ददामि तूर्य सतूर्य इत्युक्ते तूर्यादि वादकं वाद्यसहितं ददामि नहि दृशालम्बनीयाः मनुष्यैः हे नचिकेतः एतत् सर्वम् एतादृश्यः सुन्दर्यः अप्सरसः मृत्युलोके कुत्रापि न लभ्यन्ते कस्मिन्नपि देशं गच्छतु जपान् वा गच्छतु अमेरिकां वा गच्छतु भारतं वा गच्छतु कुत्रापि गच्छतु एतादृशः सुन्दर्यः कुत्रापि न लभ्यन्ते आभिः मत्प्रत्ताभिः परिचारयस्व अहम् एताः याः ददामि एतासां द्वारा भवान् सेवां कारयतु परिचारयस्व सर्वाः परिचारिका भवन्ति हे नचिकेतो मरणं मानुप्राक्षीः आत्मज्ञानविषये न पृच्छतु तदा नचिकेत अस्मादृशः कोऽपि भवति चेत् एकं स्वीकृत्य सुखेन गच्छति पर्याप्तं न आवश्यकम् अन्यत् किमपि परन्तु नचिकेता प्रत्युत्तरे सः वदति एवं नास्ति शोभावामर्तस्य दन्तकैतत् सर्वेन्द्रियाणां जरयन्ति तेजः हे यमराज हे अन्तक एतत् सर्वं तु श्वः नष्टं भविष्यति अद्य अस्ति श्वः नास्ति श्वः अभावः अनन्तरं पुनः बहून् विषयान् बहूनि सुखानि सर्वं ददाति किल एतत् सर्वं भुक्त्वा किं भविष्यति नेत्रयोः तेजः क्षीणः भवति उपनेत्रम् आवश्यकं कर्णाभ्यां श्रोतुं न शक्यते यन्त्रम् आवश्यकं कियत्पर्यन्तं यन्त्रेण श्रोतुं शक्यते पादाभ्यां चलितुं न शक्यते किं करणीयं व्हीलचेयर आवश्यकं व्हीलचेयर स्वीकृत्य किं सुखं प्राप्तव्यम् अतः एतेषां विषयानाम् उपभोगेन अस्माकम् इन्द्रियाणि सर्वाणि नश्यन्ति तेजः इन्द्रियाणां तेजः जरयन्ति समाप्तं भवति इत्यर्थः अपि सर्वं जीवितमल्पमेव भवान् यावन्त्यपि वर्षाणि ददातु कल्पान्तं ब्रह्मा यावत् जीवति तावदपि जीवामि चेत् ब्रह्मापि अन्ततो गत्वा मरणं प्राप्नोति तर्हि अस्माकं किं सर्वम् अल्पमेव अस्ति अतः हे यमराज तवैव वाहास्तव नृत्यगीते सर्वं भवतां कृतेव भवतः नृत्यं गीतं वाद्यानि वादकाः नर्तक्यः सर्वं भवतः कृते अर्थात् एकेन वाक्येन न वित्तेन तर्पणीयो मनुष्यः नचिकेतसः वाक्यमस्ति वित्तद्वारा धनद्वारा सम्पत्तिद्वारा कदापि मनुष्यः तृप्तः भवितुं नार्हति यावद् अस्ति ततोपि अधिकमेव आवश्यकम् यथा अहम् एकं श्लोकम् उक्तवान् आसम् निःशो वेष्टि शतं शती दशशतं लक्षं सहस्राधिपः लक्षेश क्षितिपालतां क्षितिपतिश्चक्रेशतां वाञ्छति चक्रेशः पुनरिन्द्रतां सुरपतिः ब्राह्मं पदं वाञ्छति ब्रह्मा शैव पदं शिवो हरिपदम् आशावधिं को गतः अहं पूर्वमेव उक्तवान् आसम् अर्थात् आशा कदापि समाप्ता न भवति इति इतोपि जन्म मरण रूप संसार दुःखात् निवृत्तिः केवलम् आत्मज्ञानेन तन्निर्णया एव आचार्यस्य उपदेशः अस्ति आत्मेच्छा व्यवसीयताम् इति अर्थात् इदानीं साधन चतुष्टय संपत्ति संपन्नाः वयं
अस्माकम् एकं कार्यम् एतदेव यत् ब्रह्म जिज्ञासा। ब्रह्म इत्युक्ते चैतन्यं, चैतन्यम् इत्युक्ते आत्मा इति सदा सर्वदा स्मरणीयम् इति। ओम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ओम शांति शांति शान्तिः। इदानीं कोऽपि किमपि प्रश्नम् इच्छति चेत् प्रष्टुं शक्यते। अहं बहु अधिकं समयं स्वीकृतवान् तथापि। नमस्ते स्वामीजी। नमस्ते। मुमुक्षुता इत्युक्ते किम्? मुमुक्षुत्वम् इत्युक्ते मोक्षो मे भूयात् इति दृढेच्छा। अर्थात मम मोक्षः भवेत् इति दृढ इच्छा। उदाहरणं यथा रामकृष्ण परमहंस समीपं स्वामी विवेकानन्दः गच्छति। अनन्तरं रामकृष्णं पृच्छति, भवान् ईश्वरं जानाति वा? रामकृष्णः वदति, अहं जानामि। ईश्वरं दृष्टवान् वा? अहं पश्यामि, यथा भवन्तः पश्यामि तथा ईश्वरमपि पश्यामि। तदा सः उक्तवान्, मां दर्शयितुं शक्नोति वा? सः उक्तवान्, आं दर्शयितुं शक्नोमि। इदानीं दर्शयितुं शक्नोति वा? उक्तवान्, यदि सः वदति, यदि भवान् इदानीं द्रष्टुं समर्थः तर्हि इदानीमपि दर्शयितुं शक्नोमि। तदा तत्र समीपे एव सागरः, अतः सागरं प्रति गच्छति विवेकानन्दं स्वीकृत्य। यदा किञ्चित् जलं तदा स्कन्दपर्यन्तं जलं यदा अथवा कटिपर्यन्तं जलम् आगच्छति तदा तत्र निमज्जनं कर्तुं वदति। अर्थात् सः जले निमग्नः भवति। तदा रामकृष्णः उपरिष्टात् तस्य मस्तके एवं हस्तं स्थापयित्वा सः बहिर्नागच्छेत् तथा किञ्चित् कालं स्थापयति। अनन्तरं विवेकानन्दः, इदानीं मरणं प्राप्स्यामि, इदानीं मरणं प्राप्स्यामि, अर्थात् बहिर्निष्कासयतु बहिर्निष्कासयतु इति बहु सः यदा प्रयासं करोति। अनन्तरं रामकृष्णः त्यजति, हस्तं त्यजति, सः बहिरागच्छन् वदति, भवान् किं करोति? मम तु प्राणाः गच्छेरन् इति आसीत्, इदानीं कथञ्चिदपि मया बहिरागन्तव्यम् आसीत्। सः उक्तवान्, हा, ईश्वरं प्राप्तुं यथा इदानीं प्राणान् रक्षितुं भवतः सर्वविध प्रयासः आसीत्, अर्थात् सर्वं त्यक्त्वा केवलं प्राणानां रक्षणं, यथैव सर्वमपि त्यक्त्वा केवलं ईश्वरविषये यदि चिन्तयति तर्हि इदानीमपि ईश्वरस्य दर्शनं कर्तुं शक्नोति। तात्पर्यं किमस्ति? सः तस्मात् कष्टात् मुक्तः भवितुं यथा मनसा बुद्ध्या शरीरेण प्रयासं करोति स्म, तथैव एतत् यत् जगत् अस्ति, एषः संसारः दुःखरूपः अस्ति, जगत् दुःखरूपम् अस्ति, एतत् कष्टकारकम् अस्ति। वारं वारं जन्म मृत्युः, पुनः एतत् सर्वं कदापि चक्रं समाप्तं न भवति। एतस्मात् कष्टात् अहं मुक्तः भवितुम् इच्छामि। मुक्ति निमित्तम् एकमात्रम् उपायः अस्ति आत्मज्ञानं। ऋते ज्ञानात् न मुक्तिः। अतः आत्मज्ञानं प्राप्तुं प्रयासः एव अस्ति मुक्तः भवितुम् इच्छा, मोक्षे इच्छा। अतः मोक्षो मे भूयात् इति दृढ इच्छा, दृढ इच्छा, तस्य अर्थः अस्ति मुमुक्षा। धन्यवादः स्वामीजी। जी ओम। अन्यस्य कस्यापि कोऽपि प्रश्नः अस्ति? न चेत् आगामिनि सप्ताहे पुनः मिलामः। धन्यवादः महोदय। धन्यवादः महोदय। धन्यवादाः महोदय। धन्यवादः वयम्। नमो नमः। धन्यवादः।